अथ 12. प्रेतसञ्जीवनम्। नामधारक उवाच गतेऽपि भगवत्यङ्गकृष्णावेणीतटाश्रमात् कस्मात्तत्रैव भजतां कार्यसिद्धिः कुतो वद। सिद्ध उवाच गतिस्थित्यासनस्वप्ना न कदापि चिदात्मनि लीलेयं मानुषी तस्य नरानुकृतिकारिणः। भाव्यतेजो भावनया यद्वत्तद्वद्विभात्यसौ एवं यद्भावनात्रेदृक् तादृग्जागर्ति तत्र सः। योगिनी वरदानादियैर्यैर्गङ्गानुजाच्छ्रुतं ते भक्त्या भजंस्तत्र तं स तत्कामदोऽभवत्। शृण्वेवं सति तत्रत्या मृतापत्यत्वदुःखिता काचिद्विजसती विप्रान् स्वस्त्यर्थं शरणं ययौ। प्रपन्नां प्रेक्ष्यतां दीनां निजभक्तिविधित्सया देवप्रेरितधीः कश्चित् तद्दैवं भूसुरोऽब्रवीत्। मृतापत्यत्वदोषांस्तु शृणु साध्विपुरार्जितान्। मृतापत्यत्वादिदोषाः प्रायशः प्रेतहेतवः। ब्रह्मः भ्रूणः वापि गोघ्नोऽश्वघ्नोऽपरार्थहृत् ब्रह्मस्वात् स्वर्णः पापी लभेज्जन्मान्तरे त्विदम्। लोहाश्मदारुचूर्णानि प्रयत्नाज्जरयेत् पुमान् ब्रह्मस्वं त्रिषु लोकेषु कः कथं जरयिष्यति। हृतस्वार्थाभिलाषेण चेन्मृतो ब्राह्मणः स तु गत्वा पिशाचतां स्वार्थी सदा स्याद्धर्तृवंशः। त्वया भवान्तरे साध्विहृतं शौनकगोत्रिणः द्रव्यं विप्रस्य सोर्भांस्ते भूत्वा प्रेतो निहन्त्युत। भोगादेवक्षयः साध्वि नान्यथारब्धकर्मणः तस्मात् प्रारब्धजफलं भुङ्क्ष्व कोत्र निवारकः। तच्छ्रुत्वा कर्णशूलाभं त्रस्तचित्ताब्रवीद्विजं भो ब्रह्मन्मानुगृह्णीष्व मुक्त्युपायमुपादिश। विप्र उवाच प्रेतौर्ध्वदेहिकं कर्म प्रायश्चित्तपुरःसरं कारयित्वाङ्गभर्ता त्वं मासमात्रं व्रतं चर। कृष्णापञ्चनदीयोगे स्नात्वा श्रीगुरुपादुकाम् उदुम्बरं चाष्टतीर्थस्नानपूर्वं समर्चय। ब्राह्मणान् भोजयित्वाथ शतद्रव्यं द्विजातये देहि शौनकगोत्राय शुद्धिस्तेनैव ते सति। ब्राह्मण्युवाच शतद्रव्यं कुतो लभ्यं मासमात्रं करोम्यहं सद्गुरोरर्चनं भक्त्या स मां पायाद्भयाद्धरिः। इति निश्चित्य सापत्या यथा निर्दिष्टमाचरत् दिनत्रयान्तरे स्वप्ने तस्या विप्रपिशाचकः। ब्राह्मणीं भीषयित्वा तां
ययाचे द्रव्यमात्मनः भीतोदुम्बरमूले सा ददर्श श्रीगुरुं हरिम् तां च तं तादृशं दृष्ट्वा पिशाचं प्राह सद्गुरुः कस्त्वं पिशाचरूपेण सतीं खेदयसेधम पिशाच उवाच यतीन्द्रत्वय्यनर्होऽयं पक्षपातोऽहमात्मनः अनयापहृतं द्रव्यं याचितुं हीदृशो भवम् श्रीगुरुरुवाच अनेन ते कथं मोक्षो बह्वमङ्गलयोनितः येनाप्यते सद्गतिस्तच्छृणुते न हितं भवेत् योऽन्यन्तरे हृतार्थोऽस्ति किं त्वत्र फलभागिनी प्राप्ता दरिद्रवंशेऽसौ लभ्यते तः कुतो धनम् अतस्तया कारयित्वा शक्त्या कर्मौर्ध्वदेहिकं त्वद्गोत्राय यथा लभ्यं दापयित्वा धनं खलु विप्राय प्रेत कस्मैचित् ततो मोक्षं ददामि ते नेदं त्वां रोचते चेत्तां रक्षामि स्वेच्छया चर पिशाच उवाच देवदेव कृतार्थोऽस्मि त्वत्पादाब्जविलोचनात् ममाद्य निष्कृतिर्जाता यथेच्छसि तथा कुरु एवं तन्निश्चयं ज्ञात्वा ब्राह्मणीं प्राह सद्गुरुः संवादो नौ श्रुतः साध्वी तथा निर्व्याजमाचर तेनासौ सद्गतिं यायाद्वंशवृद्धिश्च ते भवेत् उक्त्वैवं ध्यानगम्यो भूद्धरिर्बुद्धा भवत्सती पत्ये शशंस तत्सर्वं तथैवाचीकरत्क्रियां तया प्रेतो गतिं लेभे सानपाया बभूवः अपरे हनि तत्स्वप्ने फले विन्यस्य चांशुके तामाह भोजयित्वाजो विप्रान् भुङ्क्ष्व फले त्विति प्रबुद्धापि फले दृष्ट्वा भोजयित्वा द्विजान् फले कान्तेन साकं बुभुजे ततो भूद्गर्भिणी सती काले दत्तप्रसादेन सूर्याचन्द्रमसाविव पुत्रावसूतविप्रोऽपि जातकर्मादिकं व्यधात् ततोऽष्टमेऽब्दे ज्येष्ठस्य व्रतबन्धं चिकीर्षुणा सम्भाराः सम्भृताः पित्रा तदाद्भुतमिवाभवत् अकस्मात् सन्निपातेन ज्येष्ठपुत्रो ममारहि उच्चैरुरोद तन्माता कोरस्ताडनपूर्वकम् ब्राह्मण्युवाच हा पुत्र क्व गतोऽसि त्वं पयो मे स्रवते वृथा कतिशेषे चिरं वत्स बुद्ध्यस्वेदं पयः पिब भोजनावसरोऽयं ते भुक्त्वा रन्तुं चराङ्गणे वयस्या आह्वयन्ति त्वामुत्तिष्ठोत्तिष्ठमास्वप त्वं नोत्तिष्ठसि चेत् प्राणां त्यक्ष्याम्यग्रे तवाधुना
जाता ये पञ्चपुत्रा मे तेषां त्वं प्राणवन्मम मृते त्वयि मरिष्ये मे यतः प्राणोऽसि केवलम् रेदोहदप्रभृत्यद्य यावद्दुःखं न दापितं गर्भे नष्टास्त्रयोर्भास्तद्दुःखं त्वन्मुखवीक्षणात् मया विस्मृतमद्याकसिन्धौ त्यक्त्वा क्व यास्यसि धर्मोऽयं ते न वार्धक्ये त्राता नौ पुत्रको वद एवं तद्रुदितं श्रुत्वा तत्रत्या ऊचुरेत्यताम् किं शोचसि वृथा भीरुमृत्युर्देवर्षिदानवान् न विस्मरति कालेऽपि मनुष्याणां तु का कथा अवतारायेऽवतीर्णास्तेऽपि कालवशं गताः एवं सति वृथा शोकं त्वं मा कुरु विचारय सोवाच अहो बत पिशाचोत्थं दूरीकृत्य भयं हि मे येन देवेन यद्दत्तं फलं तद्विफलं कथं यदि तस्य मृषा वाक्यं तं भजन्ति कुतो परे बिभीषणध्रुवमुखैर्मन्तव्यं तद्धृतं कथं लोकान्तरेण याम्येतां तत्कीर्तिं सूनुना सह एवं रुदित्वा संस्कर्तुं न ददौ शवमङ्गना ग्रामे तु भोजनाभावाल्लोकास्त्रस्तास्तदैत्यहि यदृच्छया ब्रवीद्वाग्मी जटिलस्तापसः सतीम् किं शोचसि मुधा साध्विशोकस्या विषयं सुतं सुतस्तवैष देहो वा जीवो वा ब्रूहि सारतः त्वग्रक्तमांसास्थिमयो देहोऽयं पुरतस्तव जीवोजः सर्वगोऽनन्तः कोऽत्र शुग्विषयो वद कालकर्मगुणोत्पन्नं जगन्मायामयं त्विदं कथं ध्रुवं हि मन्तव्यं यथा कर्मैन्द्रजालिकम् कालकर्मगुणाद्युत्थदेहिनः स्वत्वकल्पना पुत्रादिरूपा मिथ्यैषा नद्यां काष्ठौघवच्चला त्वया ध्रुवा मतेयं चेद्वदपूर्वापरोद्भवे कस्य त्वं जननी स्त्रीर्वा के वा सम्बन्धिनस्तव जन्ममृत्युकालवशादलङ्घ्यौ दिनरात्रिवत् शरीरिणोऽङ्गे बाल्यादि यथा देहान्तरं तथा गुरुप्रसादाद्यततो भ्रमोऽयं लीयते चिरात् तेनर्थे मृत्यवे कल्प्यो जातो वै जनुषे मृतः नार्यतोपरिहार्येऽर्थे न त्वं शोचितुमर्हसि मृतशुचा पुनर्नैति नाप्युपायान्तरायुतैः ब्राह्मण्युवाच न वेदान्तार्थतत्त्वादिरोचते येन मेऽर्पितं सुफलं तत्कुतो यातं विश्वस्तव्यः सकैर्भुवि तापस उवाच यत्र त्वया वरो लब्धस्तत्र गत्वा सविस्तरं वरदं परिपृच्छेदं यास्येलं विस्तरेण भोः
तच्छ्रुत्वा शवमादाय सद्गुरोराश्रमं ययौ। तत्र पादुकयोः शीर्षं ताडयामास भामिनी। एवं निशीथा दासायं शुशोच न ददौ शवं। संस्कर्तुं स्वालयं विप्रा जग्मुस्तत्रैव दम्पती। ततो निशीथे सुष्वापसाध्वी स्वप्ने ददर्श सा। श्रीगुरुं प्राह सोऽप्येनां किं मयापकृतं हि ते। प्राणो नामैष वायुः स बहिर्यातो मुहुर्मया। आनीय पूर्ववन्यस्तस्त्यजातः शुचमङ्गने। इति दृष्ट्वा विनिद्राभूद्ददर्शोत्थितमात्मजम्। हर्षशोकान्विता साध्वी प्रेम्णा भर्तारमाह्वयत्। सोऽप्युत्थायात्मजं दृष्ट्वा रुदन्तं क्षुत्रुडाकुलं। मन्त्रवत्रिरवघ्राय मूर्ध्न्यस्तौषीत्परात्परम्। अत्रान्तरे प्रातरभूद्दग्धुं प्रापुः शवं द्विजाः। ते जीवन्तं सुतं दृष्ट्वा सर्वं श्रुत्वा स्तुवन् हरिम्। दम्पती तु ततः स्नात्वा प्रपूज्येशं सुविस्तरात्। नीराज्याभ्यर्च्य भूदेवान् जग्मतुर्निजमन्दिरम्। विद्याविनयसम्पन्नश्चिरजीवी स भाग्यभाक्। बभूवाप्येवमेवान्य आसन् पूर्णमनोरथाः। तत्राश्रान्तं स जागर्ति श्रीनृसिंहसरस्वती। अद्य कालान्तरेऽप्येवं न निद्रात्यन्यवत्कलौ। तत्रेशमाद्यं दृढभक्तियुक्ता भजन्ति ये केऽपि सदुक्तिसक्ताः। ते प्राप्नुवन्ति द्रुतमिष्टकामान्निदर्शनं त्वत्र सती सुकामा। इति श्रीद्विसाहस्र्यां श्रीगुरुचरिते ज्ञानयोगे सिद्धनामधारकसंवादे प्रेतसञ्जीवनं नाम 12। अवधूतचिन्तन श्री गुरुदेव दत्त।